सन्ततम् न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा कलासु विविधासु वा परिचितोऽस्मकम् नैव भोः कथम् मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् नटेश सुरपूजितम् तव तु कुञ्चिदाङ्घ्रिम् जनाः विचिन्त्य सकलेप्सितम् समुपयन्ति भक्ता न किम् कथम् नु विषयोन्मुखः शिवकपर्दिनम् सन्ततम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् सदाशिव भवान् स्मृतः क्षणिकतोऽपि सर्वार्तिः विना समय देशकालः भाग्यहीनस्त्वयम् त्वदीय परिचिन्तन रहित नष्ट जन्मा सदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् त्वमेव जनको मम त्वमसि मे प्रसूरुन्मनाः त्वमेव सुहृदुत्तमः त्वमसि सूनुराधादयः भवन्तमगजाधिप त्रिदश सार्वभौमत्वकम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् मृकण्डुतनयम् पुरा शमनपाश सम्पीडितम् यदीय पदपङ्कजम् शरणमेवावापस्वकम् निगत्य यमुनाग्रजम् छिदतमत्रिशूलेन।